अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाङ्कुरैः। अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाङ्कुरैः। श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। अश्रान्तं परतन्त्रितः पशुपतिः त्वन्मन्दहासाङ्कुरैः। श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्ते नवैः। वैकुण्ठैरवकुण्ठनं च कुरुते धूलीचयैर्भास्मनैः। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकम्। प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे। मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे। श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। श्रीकाञ्चीपुरदेवते मृदुवचः सौरभ्यमुद्रास्पदम्। प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकम्। मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे। श्लक्ष्णे कुड्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। किं त्रयस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं। किं त्रयस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं। पेयोषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। पेयोषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं सित्त्वनिकटं गिरो मधुरिमाभ्यासाय गव्यं पयः। किं सित्त्वनिकटं गिरो मधुरिमाभ्यासाय गव्यं पयः। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। किं त्रयस्रोतसमम्बिके परिणतं स्रोतश्चतुर्थं नवं। पेयोषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं सित्त्वनिकटं गिरो मधुरिमाभ्यासाय गव्यं पयः। श्रीकाञ्चीपुरनायकप्रियतमे मन्दस्मितं तावकम्। भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती। भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती। नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता। जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता। श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। भूषा वक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती। नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रियः शशिरुचेः उच्चाटनी देवता। श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः। सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः। पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः। पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः। वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव। वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव। श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभाचातुरी। श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभाचातुरी। सूतिष्वेतिमकन्दलस्य वसतिः शृङ्गारसारश्रियः। पूर्तिः सूक्तिझरीरसस्य लहरी कारुण्यपाथोनिधेः। वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव। श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभाचातुरी। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः। प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात्। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात्। आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम्। आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम्। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः। प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात्। आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम्। उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीला नटी। उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीला नटी। रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी। रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी। श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्याङ्कुरैः। श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्याङ्कुरैः चित्रा विद्रुममुद्रिका वितनुते मौक्तीं वितानश्रियम्। चित्रा विद्रुममुद्रिका वितनुते मौक्तीं वितानश्रियम्। उत्तुङ्गस्तनमण्डलस्य विलसत् लावण्यलीला नटी रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी। श्रीकामाक्षि तव स्मितद्युतिततिः बिम्बोष्टकान्त्याङ्कुरैः चित्रा विद्रुममुद्रिका वितनुते मौक्तीं वितानश्रियम्। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं। शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतं। शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतं। अम्भोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकम्। अम्भोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकम्। कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते। कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते। स्वाभाव्यात् तव वक्त्रमेव ललितं सन्तोषसम्पादनं। शम्भो किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतं। अम्भोजं स्वत एव सर्वजगतां चक्षुप्रियं भावुकम्। कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते। पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं। पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं। लब्ध्वा कर्मलयं च निर्मलतमां कीर्तिं लभन्ते तरां। लब्ध्वा कर्मलयं च निर्मलतमां कीर्तिं लभन्ते तरां। मुक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावका सेवकाः। मुक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावका सेवकाः। तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। पुंभिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं। लब्ध्वा कर्मलयं च निर्मलतमां कीर्तिं लभन्ते तरां। मुक्तिं पक्ष्मलयन्ति निर्मलतमां यत्तावका सेवकाः। तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन्। आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन्। इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन्। इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन्। हिंसन् संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः। हिंसन् संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् आकर्षन्नयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किञ्च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन् हिंसन् संस्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदीयमानसतमो विद्वेषणे चेष्टताम् क्षेपीय क्षपयन्तु कल्मषभयान् अस्माकमल्पस्मित क्षेपीय क्षपयन्तु कल्मषभयान् अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः पीडा कर्मठ कर्म घर्म समय व्यापारतापानल पीडा कर्मठ कर्म घर्म समय व्यापारतापानल श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनी श्रीकराः श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनी श्रीकराः क्षेपीय क्षपयन्तु कल्मषभयान् अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षि रोचिष्णवः पीडा कर्मठ कर्म घर्म समय व्यापारतापानल श्रीपातानवहर्षवर्षणसुधा स्रोतस्विनी श्रीकराः श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधिचातुरीं कलयते भक्तात्मनां प्रातिभं प्रौढां वारिधिचातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवी रीत्या विधत्ते परं सर्वं कैरवसाहचर्यपदवी रीत्या विधत्ते परं श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधिचातुरीं कलयते भक्तात्मनां प्रातिभं दौर्गत्यप्रसरास्तमपटलिका साधर्म्यमाबिभ्रते सर्वं कैरवसाहचर्यपदवी रीत्या विधत्ते परं मन्दारादिषु मन्मथारिमहिषी प्राकाश्य रीतिं निजा मन्दारादिषु मन्मथारिमहिषी प्राकाश्य रीतिं निजा कादाचित् कतया विशङ्क्य बहुशो वैषद्यमुद्रागुणः कादाचित् कतया विशङ्क्य बहुशो वैषद्यमुद्रागुणः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासना वासना सातत्येन तव स्मिते वितनुते स्वैरासना वासना मन्दारादिषु मन्मथारिमहिषी प्राकाश्य रीतिं निजां। कादाचित् कतया विशङ्क्य बहुशो वैषद्यमुद्रागुणः। श्रीकामाक्षि तदीयसङ्गमकला मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासना वासना। इन्धाने भववीतिहोत्रनिवहे कर्मौघचण्डानिल। इन्धाने भववीतिहोत्रनिवहे कर्मौघचण्डानिल। प्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं। प्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव। श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। इन्धाने भववीतिहोत्रनिवहे कर्मौघचण्डानिल। प्रौढिम्ना बहुलीकृते निपतितं सन्तापचिन्ताकुलं। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव। श्रीकामाक्षि तव स्मितद्युतिकणैः शैशिर्यलीलाकरैः। भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी। भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी। लीलाजातरते सुखेन नियम स्नानाय मेनात्मजे। लीलाजातरते सुखेन नियम स्नानाय मेनात्मजे। श्रीकामाक्षि सुधामयीव शिशिर स्रोतस्विनी तावकी। श्रीकामाक्षि सुधामयीव शिशिर स्रोतस्विनी तावकी। गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। भाषाया रसनाग्रखेलनजुषः शृङ्गारमुद्रा सखी। लीलाजातरते सुखेन नियम स्नानाय मेनात्मजे। श्रीकामाक्षि सुधामयीव शिशिर स्रोतस्विनी तावकी। गाढानन्दतरङ्गिता विजयते हासप्रभा चातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना। मज्जन्ते मधुरस्मिता मरधुनी कल्लोलजालेषु ते। मज्जन्ते मधुरस्मिता मरधुनी कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुः लोलेषु येषु स्फुटं। नैरन्तर्यमुपेत्य मन्मथमरुः लोलेषु येषु स्फुटं। प्रेमेधुन् प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। प्रेमेधुन् प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। सन्तापं विरलीकरोतु सकलं कामाक्षि मच्चेतना। मज्जन्ते मधुरस्मिता मरधुनी कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुः लोलेषु येषु स्फुटं। प्रेमेधुन् प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। चेतक्षीरपयोधि मन्मथचलाद् रागाख्यमन्थाचल चेतक्षीरपयोधि मन्मथचलाद् रागाख्यमन्थाचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी चेतक्षीरपयोधि मन्मथचलाद् रागाख्यमन्थाचल क्षोभव्यापृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां स्वादं स्वादमुदीतकौतुकरसा नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमत् आनन्दवीचीमयी आलोके तव पञ्चसायकरिपोः उद्धामकौतूहल आलोके तव पञ्चसायकरिपोः उद्धामकौतूहल प्रेङ्खन्मारुतघट्टनप्रचलिताद् आनन्ददुग्धाम्बुधेः प्रेङ्खन्मारुतघट्टनप्रचलिताद् आनन्ददुग्धाम्बुधेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा आलोके तव पञ्चसायकरिपोः उद्धामकौतूहल प्रेङ्खन्मारुतघट्टनप्रचलिताद् आनन्ददुग्धाम्बुधेः काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरा स्मितमिति व्याकुर्वते सर्वदा। सूक्तिशीलयते किमिद्रितनये मन्दस्मिता ते मुहुः सूक्तिशीलयते किमिद्रितनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेनु मन्दस्मितं माधुर्यागमसम्प्रदायमथवा सूक्तेनु मन्दस्मितं इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी श्रीकामाक्षि न पारमार्थ्यसरणी स्फूर्तौ निधत्ते पदम् श्रीकामाक्षि न पारमार्थ्यसरणी स्फूर्तौ निधत्ते पदम् सूक्तिशीलयते किमिद्रितनये मन्दस्मिता ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेनु मन्दस्मितं इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमी श्रीकामाक्षि न पारमार्थ्यसरणी स्फूर्तौ निधत्ते पदम् क्रीडा लोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि क्रीडा लोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि श्रेणी वाक्परिपाटिका मृतझरी सूतिगृहेभ्यः शिवे। श्रेणी वाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे। निर्वाणाकुरसार्वभौमपदवी सिंहासनेभ्यस्तव निर्वाणाकुरसार्वभौमपदवी सिंहासनेभ्यस्तव। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। क्रीडालोलकृपासरोरुहमुखी सौधाङ्गणेभ्यः कवि श्रेणी वाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे। निर्वाणाकुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसित ज्योतिष्कणेभ्यो नमः। आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः। पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविं पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविं। कामाक्ष्या मृदुलस्मितां शुलहरी ज्योत्स्नावयस्यान्वितां कामाक्ष्या मृदुलस्मितां शुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम्। आर्यामेव विभावयन्मनसि यः पादारविन्दं पुरः पश्यन्नारभते स्तुतिं स नियतं लब्ध्वा कटाक्षच्छविं। कामाक्ष्या मृदुलस्मितां शुलहरी ज्योत्स्नावयस्यान्विताम् आरोहत्यपवर्गसौधवलभीम् आनन्दवीचीमयीम्। इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत् इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत्। श्रीकामाक्षि भवेत् तस्य प्रसन्ना च वरप्रदा श्रीकामाक्षि भवेत् तस्य प्रसन्ना च वरप्रदा। इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत् श्रीकामाक्षि भवेत् तस्य प्रसन्ना च वरप्रदा। श्रीकाञ्चीनगरी कामकोटिपीठाधिपप्रभुः श्रीकाञ्चीनगरी कामकोटिपीठाधिपप्रभुः जीया जगद्गुरुः सैष श्रीमूकेन्द्रसरस्वती जीया जगद्गुरुः सैष श्रीमूकेन्द्रसरस्वती। श्रीकाञ्चीनगरी कामकोटिपीठाधिपप्रभुः जीया जगद्गुरुः सैष श्रीमूकेन्द्रसरस्वती। इति श्रीमूककविसार्वभौमकृतौ पञ्चशत्यां मन्दस्मितशतकं सम्पूर्णम्। हरिः ओं। श्रीगुरुभ्यो नमः। हरिः ओं।